ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयं गतकक्षायां पञ्चदशाध्यायस्य भगवद्गीतायाः पञ्चदशाध्यायस्य सिंहावलोकनं कृतवन्तः। तत्र अन्तिमः श्लोकः विपठितः अनन्तरं सिंहावलोकनं कृतम्। तत्र किं दृष्टं पञ्चदशाध्याये श्रीकृष्णः किम् उक्तवान्? सर्वस्य गीताशास्त्रस्य अर्थः अस्मिन् अध्याये अस्ति। न केवलं गीताशास्त्रस्य अपि तु सर्वस्य वेदान्तस्यापि अर्थः अस्मिन्नेव वर्तते इति उक्तवान्। इदानीम् अस्माभिः किं करणीयम्? इदानीं तत्त्वमसि इति वाक्यस्य चर्चा वर्तते खलु। तत्त्वमसि इति अन्तिमषट्के कथं साधकेन ब्रह्म भवितव्यमिति, कथं साधकेन ब्रह्म भवितव्यमिति इति खलु प्रश्नः। साधकः साधकेन किं करणीयं भवति? चित्तस्य शुद्धिः करणीया भवति। चित्तस्य शुद्धिः करणीया भवति, चित्तशुद्धिः प्राप्तव्या भवति। अथवा एवं चित्तशुद्धिः कथं प्राप्तव्या भवति? अस्माकं गुणानां विश्लेषणं करणीयम्। चतुर्दशाध्याये अपि गुणानां प्रभावः, गुणाः कथं बध्नन्ति मनुष्यम् इति चतुर्दशाध्याये उक्तमासीत्। एवमेव कुत्र तत्र तत्र पूर्वाध्यायेषु अपि तत्र तत्र के गुणाः अभ्यस्तव्याः इत्यपि तत्र तत्र वर्णितमासीत्। परन्तु इदानीं सप्तदश अष्टादश अध्यायेषु किं भवति? तत्र विस्तरेण अस्माकं गुणानाम्, अस्माकं प्रवृत्तिः कथं भवति, कथम् अस्माकं गुणाः आसुरीगुणाः सन्ति, सात्विकी गुणाः सन्ति, अथवा दैवी गुणाः सन्ति, तेषां वर्णनं। के गुणाः अस्माकं साधनमार्गे अस्माकम् उपयोगिनः भवन्ति, के गुणाः अत्र प्रतिद्वन्द्विनः भवन्ति, अथवा विघ्नानि भवन्ति, अवरोधाः भवन्ति इति वा। के गुणाः अध्यात्ममार्गे केचन गुणाः उपकुर्वन्ति, केचन गुणाः विघ्नानि भवन्ति। के गुणाः इति अस्माभिः द्रष्टव्यमस्ति। इदानीं षोडशाध्यायस्य आरम्भः करणीयः। षोडशाध्यायस्य नाम दैवासुरसम्पद्विभागयोगः इति। सम्पद्विभागयोगः इति। दैवी सम्पत्, सम्पत् इति शब्दस्य अर्थः अन्यः दत्तः। डिक्षनरी यदि कोशं पश्यामः चेत् सम्पत् इत्यत्र अर्थः अन्यः दत्तः, सम्पद् इति शब्दस्य अर्थः अन्यः दत्तः अस्ति। अतः अहं यद्यपि वयं सामान्यरीत्या सम्पत् सम्पत् इत्येव वदामः, परन्तु कोशे सम्पद् इति सुष्ठु शब्दः इति सुष्ठु प्रयोगः इति दृश्यते। अतः दैवी सम्पद्, आसुरी सम्पद् इति अहं वदिष्यामि। यदि सम्यक् ज्ञातव्यः चेत् कश्चित् वैयाकरणः प्रष्टव्यः भवति। सम्पत् सुष्ठु वा, सम्पत् अपि समीचीनं वा, सम्पद् इत्येव वक्तव्यं वा इति कश्चित् वैयाकरणः एव वक्ष्यति। इदानीं वयं पश्यामः अत्र दैवी सम्पद् नाम किम्, आसुरी सम्पद् नाम किम् इति। दैवी सम्पद्, आसुरी सम्पद् इति सम्पद् द्वयम् अत्र वर्णितमस्ति अस्मिन् अध्याये। सम्पद् द्वयम् अत्र वर्णितमस्ति। कस्मात् कारणात् इत्युक्ते प्रथमं वयं सम्पद् इति शब्दस्य उपयोगः कः इति वयं पश्यामः। सर्वत्र अस्माकं लोक अनुभवः एवमस्ति। लोके सर्वत्रापि सर्वेषु व्यवहारेषु सम्पद् अपेक्ष्यते। सम्पद् इत्युक्ते धनं। सम्पद् इत्युक्ते वयं सम्पन्नः इति वदामः। सम्पद् यस्य अस्ति सः सम्पन्नः इति। सम्पद् यस्य समीपे वर्तते सः सम्पन्नः इति। सम्पद् इति शब्दः किं तत्र स्त्रीलिङ्गशब्दः। सम्पद् इति शब्दः स्त्रीलिङ्गशब्दः। अत एव वयं दैवी सम्पद्, आसुरी सम्पद् इति वदामः। दैवी सम्पद्, आसुरी सम्पद् इति। दैवी सम्पद् कस्मात् कारणात् इत्युक्ते कुत्रचित् उदाहरणतया अस्माभिः कुत्रचित् गन्तव्यम्, अमेरिका गन्तव्यं वा, अन्यत्र देहलीं प्रति गन्तव्यं वा, हैदराबादतः
सम्पदपेक्षिता अस्ति। सम्पद् इत्युक्ते धनमपेक्षिता अस्ति। एवमेव लौकिकव्यवहारेषु सर्वत्र सम्पत् इति शब्दस्य अर्थः धनम् इति वा धनमिति एव भवति। धनं धान्यम् अष्टलक्ष्म्यः अष्टलक्ष्म्यः इति वदामः। अष्टलक्ष्म्यः इति अष्टलक्ष सन्तानलक्ष्मी धनलक्ष्मी धान्यलक्ष्मी इत्येवं सर्वाः लक्ष्म्यः सन्ति खलु। एवं लक्ष्मीः या वर्तते सा सम्पत् इति वर्ण्यते। परन्तु अत्र अध्यात्ममार्गे लक्ष्म्याः प्रसक्तिः नास्ति, तत्र अस्माकं गुणानां प्रसक्तिः वर्तते। अध्यात्ममार्गे किं भवति, कीदृशी सम्पत् तत्र अपेक्षिता इत्युक्ते दैवी सम्पद् अपेक्षिता इति अत्र विषयः। मुमुक्षोः कीदृशी कीदृशी सम्पत् उपयुक्ता भवति, कीदृशी सम्पद् विघ्नरूपेण भवति इति अस्माभिः ज्ञातव्यम्। इदानीम् अत्र अध्यात्ममार्गे अथवा आध्यात्मिकी सम्पत् द्विविधा अत्र अस्मिन् अध्याये प्रदर्शिता। एका दैवी सम्पत्, अन्या आसुरी सम्पत् इति। देवाः असुराः इति शब्दयोः अर्थः कः? बहुवारम् अस्माभिः तत्र दृष्टमस्ति पूर्वाध्यायेषु वयं दृष्टवन्तः। देवाः इत्युक्ते आकाशे वर्तमानाः केचन सुन्दरपुरुषाः सुन्दराकाराः। असुराः इत्युक्ते तत्रैव आकाशे मेघानाम् उपरि स्थित्वा तत्र कलहमानाः भवन्ति। देवाः अत्यन्तसुन्दराङ्गाः, असुराः किं तुन्दिलाः वा, तेषां किं तत्र शृङ्गाणि भवन्ति इति वा अस्माकं कल्पना भवति। अत्यन्तं विकृतरूपाः एते इति, ते सर्वदा कलहमानाः भवन्ति इति अस्माकं पुराणेषु वयं पश्यामः। सिनिमा माध्यमेषु वयम् एवमेव पश्यामः। परन्तु वेदान्तशास्त्रं किं वदति इत्युक्ते दैवाः असुराः वा राक्षसाः वा अस्माकं प्रवृत्तिरेव कदाचित् दैवी प्रकृतिः वर्तते, कदाचित् आसुरी प्रकृतिः वर्तते, कदाचित् राक्षसी प्रकृतिः इति तिस्रः प्रकृतयः पूर्वाध्यायेषु अस्माभिः दृष्टं। पूर्वाध्यायेषु इत्युक्ते नवमाध्यायस्य श्लोकम् एकवारं स्मारयामि। नवमाध्याये द्वादश श्लोको वा, द्वादश श्लोके मोघाशा मोघकर्माणो मोहज्ञाना विचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः इति। राक्षसी प्रकृति, आसुरी प्रकृति, राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः इति तत्र द्वादशाध्याये उक्तमस्ति। अत्र राक्षसी प्रकृति, आसुरी प्रकृतिः इति प्रकृतिद्वयं तत्र उक्तम्। अनन्तरश्लोके अर्थात् त्रयोदशश्लोके महात्मानस्तु मां पार्थ दैवी प्रकृतिमाश्रिताः इति अत्र उक्तम्। अर्थात नवम अध्याये किमुक्तं, दैवी प्रकृति, आसुरी प्रकृति, राक्षसी प्रकृति इति तिस्रः प्रकृतयः तत्र उक्ताः। परन्तु अत्र अस्मिन् अध्याये आसुरी प्रकृति, दैवी प्रकृति द्वयोः द्वौ अपि अथवा द्वे अपि एकीकृत्य एकस्यामेव राशौ तत्र दर्शितमस्ति। एकस्यामेव राशौ तत्र अथवा कोटौ कोटि इति शब्दः वर्तते खलु। कोटि इत्युक्ते केटगरी। एकस्यामेव कोटौ अत्र दर्शितमस्ति आसुरी राक्षसी इति। द्वयोर्मध्ये को भेदः? असुरः राक्षसः इत्युक्ते द्वयोर्मध्ये को भेदः इत्यपि वयं दृष्टवन्तः तत्रैव तस्मिन्नेव समये। तत्र मधुसूदनसरस्वती व्याख्यायां किमस्ति इत्युक्ते विषयभोगप्राधान्येन मधुसूदनसरस्वती महाशयः एवं लिखन्ति तत्र विषयभोगप्राधान्येन रागप्राबल्यात् आसुरीत्वं। रागप्राबल्यात् मम एकस्मिन् विषये अत्यन्तं रागः वर्तते। एकस्मिन् विषये अत्यन्तं रागः वर्तते। तत्रैव विषयभोगः एव मम अहं तदेव लक्ष्यं, तदेव प्रधानं जीवने इति मम चिन्तनं वर्तते। इन्द्रियभोगाः एव तत्र लोके उत्तमाः इति वा प्राप्तव्याः इति वा मम भावना वर्तते। इन्द्रियभोगानाम् अपेक्षया किञ्चित् उत्कृष्टं वर्तते इति मम मनसि कदापि न आयाति। तदानीम् अहम् असुरः इति। यदि भोगानां प्राप्त्यर्थं यथा रावणासुरः किं करोति, सीताम् अपहृत्य गच्छति, तत्र पीडां ददाति।
अन्येषां पीडां यदा ददाति, अन्येषां हिंसनं यदा करोति, सा प्रकृतिः राक्षसी प्रकृतिः इत्यपि तैः तत्र वर्णितमस्ति। तत्र विषयभोगप्राधान्येन रागप्राबल्यात् आसुरीत्वं, हिंसाप्राधान्येन द्वेषप्राबल्यात् राक्षसीत्वम् इति तत्र मधुसूदनसरस्वत्याः व्याख्यायां दृष्टमस्ति। एवम् आसुरी प्रकृति दैवी प्रकृति इति द्वयोः मेलनं कृत्वा अत्र आसुरी सम्पत्, आसुरी प्रकृतिः इति अत्र वर्तते, परन्तु तत्र अस्मिन् पूर्वाध्याये आसीत्, इदानीम् आसुरी सम्पत् इति वर्णिता अस्ति, परन्तु द्वयोर्मध्ये भेदः नास्ति। भेदः नास्ति, आसुरी सम्पत् इति वा आसुरी प्रकृतिः इति वा भेदः नास्ति। आसुरी प्रकृतिः एव गुणाः खलु। प्रकृतिः इत्युक्ते गुणाः एव, सत्त्वगुणः रजोगुणः तमोगुणः, स प्रकृतिरेव गुणाः। अत एव तत्र अस्मिन् अध्याये अपि आसुरी सम्पद् इत्युक्ते किं वदन्ति, अत्र तत्रापि अस्माकम् अस्मिन् अध्याये अपि अस्माकं गुणानामेव वर्णनं, गुणानां प्रभावेन अस्माकं प्रवृत्तिः कीदृशी अस्ति इति। गुणानां प्रभावेन अस्माकं मनसि रागद्वेषादयः जायन्ते, तेषां वर्णनम् अत्र कृतमस्ति अस्मिन् अध्याये। अतः देवाः असुराः इत्युक्ते अस्मासु एव सन्ति, मनुष्येषु एव सन्ति। तत्र बृहदारण्यकोपनिषद्वाक्यमपि मया पूर्वम् एकवारं वा बहुवारं वा श्रावितमिति मन्ये। देवाः असुराः इत्युक्ते तत्र द्वयाः प्राजापत्याः बृहदारण्यकोपनिषदि उद्गीतब्राह्मणम् इति एकः अध्यायः वर्तते। तस्मिन् अध्याये एकं वाक्यं वर्तते, द्वयाः प्राजापत्याः इत्युक्ते प्रजापतेः सन्तानं, प्रजापत्याः द्वयाः के ते इत्युक्ते देवाश्च असुराश्च इति, देवाश्च असुराश्च इति, देवाः असुराः। तत्र देवाः असुराः के इति शङ्कराचार्याणां भाष्यं तत्र पश्यामः चेत् न केवलं बृहदारण्यकभाष्ये अपि तु अन्यत्रापि अयं प्रसङ्गः आगच्छति, कुत्र छान्दोग्योपनिषदि। तत्रापि किं लिखन्ति ते इत्युक्ते देवाः शास्त्रोद्भासिता इन्द्रियवृत्तयः इति लिखन्ति। शास्त्रेण उद्भासिताः इत्युक्ते प्रकाशिताः, भा इत्युक्ते प्रकाशः खलु, उद्भासिताः प्रकाशिताः अर्थात् अस्माकं कर्माणि सर्वाणि शुद्धानि भवन्ति, अस्माकं प्रवृत्तिः अत्यन्तं शुद्धा भवति, अस्माकं लोके व्यवहारः शुद्धः भवति। एवं शास्त्रोद्भासिता इन्द्रियवृत्तयः या भवन्ति, ताः वृत्तयः एव देवाः इति। असुराः तद्विपरीताः, विपरीताः इत्युक्ते आपोजिट् टु दट्, तद्विपरीताः। शास्त्रेण उद्भासिताः वृत्तयः इत्युक्ते अस्माकं भावनाः वा प्रवृत्तिः वा लोके अन्येषां प्रति अस्माकं वर्तनं वा सर्वेपि स्वीकरणीयाः। असुराः तद् विपरीताः। अत एव देवासुरसङ्ग्रामो नाम अस्माकं मनसि एव वर्तमानः आध्यात्मिकसङ्ग्रामः इति ते लिखन्ति अत्र। आध्यात्मिकसङ्ग्रामः इति शङ्कराचार्याणां शब्दः, आध्यात्मिकसङ्ग्रामः इति। यत् अध्यात्मं वर्तते तदेव अधिदैवरूपेण पुराणेषु वर्णितं दृश्यते। अध्यात्मम् अधिदैवम् अधिभूतम् इति वयं जानीमः खलु। अध्यात्मम् इत्युक्ते आत्मनि यद् वर्तते तद् अध्यात्मम्, अधिदैवं देवलोके लोकः इति वदामः खलु, तस्मिन् स्तरे यद् वर्तते तदेव अधिदैवमिति। अधिभूतम् इत्युक्ते अस्माकं प्रपञ्चे एव बहिः यत् वर्तते तदेव वायुः अग्निः इत्यादीनि सर्वाणि अधिभूतम् इति वदामः। आध्यात्मिकम् इत्युक्ते अध्यात्मसम्बन्धि आध्यात्मिकम्, अधिभूतसम्बन्धि आधिभौतिकम्, अधिदैवसम्बन्धि आधिदैविकमिति। यत् अध्यात्मस्तरे वर्तते तदेव अधिदैविक अथवा अधिदैविकस्तरे वर्तते इति। यत् अध्यात्मस्तरे वर्तते अर्थात् अस्माकं मनसि वर्तमानः सङ्ग्रामः एव देवानां राक्षसानां मध्ये सङ्ग्रामः इव तत्र पुराणेषु वर्णितं दृश्यते। एवम् अत एव अत्र दैवी प्रकृति दैवी सम्पत् आसुरी सम्पत् इत्युक्ते अस्माकं मनसि एव अथवा अस्माकं मनसि इत्येव वक्तव्यम्, अस्मासु एव या प्रवृत्तिः वर्तते सा प्रवृत्तिरेव तत्र स्वीकरणीया इति अत्र राशिद्वयम् अत्र दर्शितमस्ति।
अध्यात्ममार्गे या सम्पत् उपकरोति सा एव दैवी सम्पत्। या सम्पत् विघ्नं विघ्नं भवति तदेव स एव सा सम्पदेव आसुरी सम्पत् इति। विघ्नम् इति वा विघ्नः वा, विघ्नस्तस्य न जायते, विघ्नः इति पुंलिङ्गशब्दः अपि वर्तते। अवरोधः, विघ्नः अवरोधः भवति, सा सम्पत् आसुरी सम्पत् इति ज्ञातव्यः। इदानीं किम् अध्यायस्य वयं स्वरूपं पश्यामः चेत् षोडशाध्यायस्य षोडशाध्यायमति वा षोडशः अध्यायः इति द्वयोः अवग्रह तत्र स्थापितं चेत् षोडशोऽध्यायः इति वक्तुं शक्नुमः। षोडश प्लस् अध्यायः षोडशाध्यायः द्विधा अपि वक्तुं शक्नुमः, षोडशाध्यायः अथवा षोडशोऽध्यायः इति। एवम् अध्यायस्य स्वरूपं पश्यामः चेत् तत्र अध्याये कति श्लोकाः, चतुर्विंशतितमश्लोकाः सन्ति। 24 चतुर्विंशतितमश्लोकाः सन्ति। तस्मात् शास्त्रं प्रमाणन्ते इति चतुर्विंशतितमश्लोकः। एवं तत्र चतुर्विंशतिश्लोकाः सन्ति। तत्र प्रारम्भश्लोकेषु इत्युक्ते प्रथमश्लोकादारभ्य पञ्चमश्लोकपर्यन्तं दैवी सम्पत् कीदृशी, आसुरी सम्पत् कीदृशी इति तयोः द्वयोः अपि वर्णनं दृश्यते। संक्षेपेण तत्र वर्णनमस्ति। आसुरी सम्पत् बहुधा दृश्यते लोके। दैवी सम्पत् अल्पा एव दृश्यते, परन्तु आसुरी सम्पत् सर्वत्र दृश्यते इति कारणात् आसुरी सम्पद् विस्तरेण अत्र अस्मिन् अध्याये वर्णिता अस्ति। षष्ठश्लोकादारभ्य प्रायः 20तमश्लोकपर्यन्तं कति श्लोकेषु अर्थात् षोडश श्लोकेषु किम् आसुरी सम्पद् अतिविस्तरेण तत्र वर्णिता अस्ति। आसुरी सम्पत् अस्माभिः वर्जनीया इति। दैवी सम्पद् प्राप्तव्या, आसुरी सम्पद् वर्जनीया, अथवा दैवी सम्पद् इति पथ्यम् इत्युक्ते यत् अनुसरणीयं, पथि योग्यं पथ्यमिति। अर्थात् अस्माभिः अनुसरणीयं पथ्यम्, अस्माभिः त्यक्तव्यम् अपथ्यमिति। अपथ्यं परिहार्यं किं वर्जनीयम् इति। वर्जनीयं यत् वर्तते, या सम्पत् सा आसुरी सम्पत् इति तत्र विस्तरेण वर्णिता अस्ति। षष्ठश्लोकादारभ्य 20तमश्लोकपर्यन्तम्। अनन्तरम् एकोनविंशति अनन्तरं अनन्तरं किं वर्णितम् इत्युक्ते तेषाम् आसुरी सम्पद् ये जनाः आसुरी प्रकृत्या सम्पन्नाः इति वा, आसुरी सम्पद्युक्ताः इति वा, आसुरी सम्पद्युक्ताः जनाः ये भवन्ति तेषां का गतिः, कीदृशान् लोकान् ते प्राप्नुवन्ति, ते उत्तमान् लोकान् प्राप्नुवन्ति वा न वा इति अध्याये अन्तिमश्लोकेषु तत्र वर्तते। अनन्तरम् अन्तिमश्लोकेषु अर्थात् श्लोकद्वये त्रयोविंशतितम चतुर्विंशतितम श्लोकयोः किं वर्णितमस्ति? 23-24 त्रयोविंशतितम चतुर्विंशतितम श्लोकयोः किं वर्णितम् इत्युक्ते शास्त्रमेव अस्माकं सर्वेषामपि प्रमाणं। यत् शास्त्रे विहितमस्ति, विहितम् इत्युक्ते प्रिस्क्रैब्ड्, यत् शास्त्रे विहितमस्ति तदेव अस्माभिः सर्वैरपि करणीयं। शास्त्रमेव अस्माभिः प्रमाणम् इत्युक्ते that is the standard, or rather that is the authority, तदेव अनुसरणीयम् इति अत्र श्लोकद्वये तत्र वर्णितमस्ति। सर्वत्रापि श्लोके अध्याये सर्वत्रापि किं पश्यामः इत्युक्ते अस्माकं मनुष्येषु इत्युक्ते प्रपञ्चे मनुष्येषु दृश्यमानाः उत्तमगुणाः, दृश्यमानाः अधमगुणाः, सर्वे गुणाः अपि अत्र वर्णिताः सन्ति इति तेषां ह्यूमन् बिहेवियर् सर्वमपि अत्र वर्णितमस्ति इति वक्तुं शक्नुमः। ह्यूमन् बिहेवियर् सर्वमपि अत्र वक्तुं शक्नुमः। अस्माकं भावना, अस्माकं प्रवृत्तिः कीदृशी भवति इति अस्मिन् अध्याये वर्णितमस्ति। इदानीं अत्र अस्मिन् अध्याये सर्वे श्लोकाः अपि भगवतः वचनानि एव। अत्र अर्जुनस्य प्रश्नः नास्ति, सर्वे श्लोकाः भगवता एव उक्ताः। श्रीनिवास कृपया पठतु प्रथमं श्लोकम्। आचार्य। अथ दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः
दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। तत्र अस्मिन् श्लोके अनेके उत्तमगुणाः उक्ताः। उत्तमगुणवन्तः उत्तमगुणवान् कथं भवति इति। अभयं सत्त्वसंशुद्धिः इति एक एव शब्दः, सत्त्वस्य संशुद्धिः इति। ज्ञानयोग ज्ञानयोगव्यवस्थितिः इति एक एव शब्दः, समासः, ज्ञानयोगव्यवस्थितिः। दानं दमः च यज्ञः च स्वाध्यायः तपः आर्जवम् इति अनेके गुणाः तत्र उक्ताः। किं तत्र किं तेषाम् अर्थः इत्युक्ते अभयम् अभयम् इति शब्दस्य यदि वयं शङ्कराचार्याणां भाष्यमपि पश्यामः चेत् अभयं शब्दस्य कः अर्थः? अभयम् इत्युक्ते भयाभावः इति ते लिखन्ति। अभयम् इत्युक्ते भयस्य अभावः, न प्लस् भयम् अभयम् इति खलु। भयाभावः भयाभावः कथं भवति? अभीरुता इति शङ्कराचार्याः लिखन्ति। अभीरुता अभीरुत अभीरुत्वम्, अभीरुत अथवा भयाभावः इति वा। किं तत्र अस्मात् कारणात् अस्माकं सर्वेषामपि अनेकेषु अनेकेषु सन्दर्भेषु वा अनेकेषु प्रदेशेषु वा अनेकेभ्यः जनेभ्यः वा भयं भवति। भयम् अस्माकं सर्वदा भवति एव। कस्मात् कारणात् इत्युक्ते केचित् जनाः किं धर्म द्वेषिणः सन्ति, अतः तेषां विषये अस्माकं वैरिभावः वर्तते। यदा वैरिभावः वर्तते तदानीं भयं भवति तेभ्यः, अस्माकं मनसि भयं भवति। एवं भयं भवति। वयं भयं कदा न भवति? यदि मुमुक्षुः साधनमार्गे वर्तमानः कश्चित् तान् सर्वानपि दूरीकृत्य केवलम् आत्मचिन्तने एव वर्तते, तदानीं तस्य धैर्यं भवति। धैर्यं कदा भवति इत्युक्ते अभयम् अभयम् इत्युक्ते धैर्यं कदा भवति? यदा अस्माकं शत्रवः एव न सन्ति। अस्माकं अजातशत्रुः इति धर्मराजस्य तत्र धर्म किं तत्र बिरुदम् इति वक्तुं शक्नुमः। धर्मराजं बिरुदम् इति न केनचित् दत्तं, परन्तु अजातशत्रुः इति महाभारते वर्णितमस्ति खलु। अजातशत्रुः इति शब्दः वर्तते इति वयं सर्वे जानीमः। अजातशत्रुः इत्युक्ते यद्यपि शत्रवः अनेके सन्ति तत्र, तस्य मनसि शत्रुत्वं नास्ति तेषां प्रति। अत एव सः सर्वदा अभीरुः एव वर्तते। अभीरुः एव वर्तते अर्थात् तस्य मनसि अभयं वर्तते इति। अभयं अन्येषां अन्ये जनाः, अन्ये सर्वेषां जनानां कथं वर्तते? सर्वे जनाः कथं वर्तन्ते इत्युक्ते अस्माकं सर्वेषामपि अनेकेषु विषयेषु भयं वर्तते। यदि कश्चित् सन्यासी भवति चेत्, यः कश्चित् मुमुक्षुः भवति चेत् तस्य विषयः कः इत्युक्ते सर्वभूतसुहृत् शान्तः इति भागवतं वर्णयति। सर्वभूतसुहृत् शान्तः इति उद्धवं प्रति श्रीकृष्णः वदति। सर्वभूतसुहृत् यदि यः कश्चित् मनुष्यः सर्वेषु भूतेषु तत्र तस्य मैत्रीभावः एव वर्तते। मैत्री करुणा मुदित उपेक्षाणाम् इति यथा पतञ्जलि सूत्रे वर्तते, तथा सर्वेषु भूतेषु तस्य मनसि मैत्रीभावः एव वर्तते। यस्य मनसि मैत्रीभावः वर्तते तस्य शत्रवः एव न सन्ति। यदि शत्रवः एव न सन्ति तस्य मनसि भयमेव न भवति। अत्र मुमुक्षोः विषयः न केवलं मुमुक्षोः विषयः, अपि तु संसारिणः अपि विषयः। यदि वयं शङ्करानन्दव्याख्यां पश्यामः चेत् शङ्करानन्दव्याख्यायां एते लिखन्ति, तस्य अर्थः एवमस्ति: स्वधर्मानुष्ठानात् धैर्यवर्तनम्। अहं मम धर्मस्य अनुष्ठानं सम्यक् करोमि। मम धर्मः इत्युक्ते क्षत्रधर्मः। उदाहरणतया अर्जुनं स्वीकरोतु अथवा धर्मराजं स्वीकरोतु। धर्मराजः इति क्षत्रियः, अर्जुनः अपि क्षत्रियः। स्वधर्मम् आचरति। स्वधर्माचरणे सम्यक् तत्र किमपि तत्र धर्मानुष्ठाने न कश्चित् लोपः वर्तते। अत एव सः धैर्येण वर्तते। यद्यपि सः कमपि युद्धे हन्ति, तथापि स्वधर्माचरणम् इति कृत्वा तस्य मनसि भयं न नरकस्य वा कस्यापि वा भयं न भवति। अतः आधिभौतिक शङ्करानन्दः एवमपि लिखन्ति: आधिभौतिकदुःखानि प्राप्तानि चेदपि
ये कानिचन आदिभौतिकदुःखानि भवन्ति एव। आदिभौतिकदुःखम् इत्युक्ते अहं कुत्रचित् बहिः गच्छामि, महान् आतपः वर्तते, अथवा किमपि अन्यत् कश्चित् क्लेशः वर्तते, तेषां सर्वेषां क्लेशानां सहनं तितिक्षा इत्यपि तत्र स्वीकरणीया। तत्र धैर्येण अहं तान् सर्वान् सहामि, तत्रापि तस्मिन् सन्दर्भे अपि। परन्तु स्वधर्मानुष्ठानात् धैर्येण वर्तनमिति अत्यन्तम् उत्तमा व्याख्या इति मम मनसि तत्र भावना अस्ति। स्वधर्मानुष्ठानात् अहं मम धर्मं सम्यक् आचरामि, अत एव मम मनसि धैर्यं वर्तते इति। यद्यपि क्षत्रियधर्मः वर्तते, क्षात्रधर्मे कमपि कमपि किं कस्मै अपि दण्डं ददाति राजा, तथा तत्रापि तस्य मनसि भयं न भवति। एवम् अभयम् इति। सत्त्वसंशुद्धिः, सत्त्वमित्युक्ते अन्तःकरणं, सत्त्वशब्दस्य अन्तःकरणम् इति वयं जानीमः खलु। सत्त्वसंशुद्धिः, अन्तःकरणस्य शुद्धिः। अन्तःकरणस्य शुद्धिः इत्युक्ते किम्? लोकव्यवहारसमये वयं सर्वेपि सर्वदा लोकव्यवहारः वर्तते खलु, बहुभिः जनैः तत्र जनैः सह कश्चित् व्यवहारः भवति। कुत्रचित् होटेल् मध्ये गच्छामः, अन्यत्र गच्छामः, किमपि आपणं गच्छामः, सर्वत्रापि लोकव्यवहारः भवति। व्यवहारसमये अथवा व्यवहारकाले वञ्चना, माया इत्यादि वर्जनम् इति शङ्कराचार्याः लिखन्ति। अन्तःकरणशुद्धिः इत्युक्ते व्यवहारकाले वञ्चना, माया, असत्यादि वचनम् इत्यादि न भवन्ति इति। संव्यवहारेषु परवञ्चना, माया, अनृतादि परिवर्जनम् इति ते लिखन्ति। अनृतम् इत्युक्ते असत्यवचनम्, वचनस्य वर्जनं। सत्यं न वदामि, सत्यमेव वदामि, स एव सत्त्वसंशुद्धिः इति, अन्तःकरणस्य शुद्धिः इति। अनन्तरं अर्थात् शुद्धभावेन, परिशुद्ध अत्यन्तं शुद्धभावेन लोकव्यवहारः, लोके व्यवहारः इति चिन्तनीयम्, अत्र ज्ञातव्यम्। अनन्तरं च ज्ञानयोगव्यवस्थितिः, अर्थात् ज्ञानयोगे सर्वदा अवस्थानमिति। ज्ञानयोगः इति तृतीयाध्यायस्य प्रथमश्लोके एव वयं प्रथमश्लोके वा द्वितीयश्लोके दृष्टवन्तः। तत्र लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् इति श्रीकृष्णः उक्तवान् खलु। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् इति अत्र कर्मयोगः, योगिनाम् इत्युक्ते कर्मयोगिजनाः ये जनाः सन्ति तेषां सर्वेषामपि कर्मयोगः इति। कर्मयोगः इत्युक्ते तत्र आत्मसंयमयोगः, ध्यानयोगः इत्यादि सर्वेपि कर्मयोगस्य विभागाः एव इति वयं दृष्टवन्तः। ज्ञानयोगः इत्युक्ते किम्? ज्ञानयोगः इत्युक्ते श्रवणमनननिधिध्यासनादीनि, एवमेव वैराग्यस्य अभ्यासः। वैराग्याभ्यासः पुनः कर्मयोगस्य इति कोटौ पतति। परन्तु द्वयोः अपि तत्र मेलनमपेक्षितमस्ति। ज्ञानकर्मसमुच्चयः न भवति, परन्तु ज्ञानयोगः इत्युक्ते ज्ञानम् इति शब्दस्य शङ्कराचार्यः किं लिखति इत्युक्ते आत्मज्ञानम्। योगः इति शब्दस्य किं लिखन्ति? तस्यैव ज्ञानस्य आत्मसंवेद्यतापादनम् इति। आत्मसंवेद्यता इत्युक्ते तस्यैव ज्ञानस्य अनुसन्धानं सदा कुर्मः। श्रवणं वेदान्तवाक्यानां श्रवणं करोति, अर्थमपि मननद्वारेण किं तत्र स्पष्टरूपेण जानाति, स्पष्टरूपेण मनसि धारयति। अनन्तरम् आत्मानुसन्धानम् इत्युक्ते तत्त्वमसि इति शास्त्रं वदति, मया प्रयत्नः करणीयः, तत्त्वमसि इति अनुभवं प्राप्तुं प्रयत्नः करणीयः चेत् किं करणीयं मया? चित्तशुद्धिः प्राप्तव्या इत्येवं प्रयत्नं करोति खलु। स एव ज्ञानयोग सः तादृशी स्थितिः एव ज्ञानयोगव्यवस्थितिः इति। ज्ञानयोगे एव व्यवस्थितिः इत्युक्ते व्यवस्थानं, तत्रैव मनसः स्थापनमिति। ज्ञानयोगे सर्वदा मनसः स्थापनम्। अनन्तरं च दानं दमश्च यज्ञश्च, एते सर्वेपि गृहस्थानामपि न केवलं सन्यासिनः अपि तु गृहस्थाः अपि तत्र स्वीकृताः खलु। अध्यात्ममार्गे न केवलं सन्यासिनः भवन्ति, गृहस्थाः अपि भवन्ति, ब्रह्मचारिणः अपि भवन्ति, अनेके जनाः अध्यात्ममार्गे भवन्ति।
दानं दानं शब्दस्य अर्थः कः? यथाशक्ति संविभागः इति आचार्याः लिखन्ति। यथाशक्ति दानमित्युक्ते अस्माकं पुराणेषु वयं शिबिचक्रवर्ती इति जनान् पश्यामः इति तादृशान् जनान् पश्यामः हरिश्चन्द्रः इति वा ते यत्किञ्चित् यद्यत् वर्तते तेषां समीपे सर्वं प्रयच्छन्ति सर्वमपि प्रयच्छ तत्र दत्वा दरिद्राः भवन्ति। एवं न वदति अत्र दानशब्देन एवं न उक्तमस्ति अत्र यथाशक्ति संविभागः इति तत्रापि तत्र तैत्तिरीयोपनिषदि वयं न दृष्टवन्तः तैत्तिरीयोपनिषदि यदि तैत्तिरीयोपनिषद् अस्माभिः पठ्यते चेत् तत्र प्रथमवल्यामेव एकादश अनुवाके दानशब्दस्य दानविषये किम् उक्तम् इत्युक्ते श्रद्धया देयम् अश्रद्धया अदेयम् श्रिया देयम् प्रिया देयम् संविदा देयम् इत्यादि वचनानि सन्ति तत्र। अर्थात् अस्माकं शक्तिम् अनुसृत्य दातव्यम्। यदि अहं मम समीपे $1,000,000 वर्तन्ते एकमेव डालर् ददामि चेत् यथाशक्तिदानं नास्ति यथाशक्तिदानं न भवति। एकमेव यदि मिलियनीर् भूत्वा $1 ददामि चेत् कस्मैचित् मनुष्याय अथवा कस्यचित् उत्तम यज्ञकर्मणि वा यदि अत्यन्तं स्वल्पं धनं ददामि चेत् तत् निकृष्टं दानं भवति। अत्यन्तं निकृष्टं दानं भवति। दानं यथाशक्ति विभागः इति दानस्य विषये अपि अग्रिम अनन्तराध्याये श्रीकृष्णः एव वक्ष्यति। दानं कीदृशं दानं सात्विकं दानं तामसं दानम् इत्यादि विषये श्रीकृष्णः अग्रे वक्ष्यति। एवमेव दमः दानं दमश्च यज्ञश्च दानं दमः इत्युक्ते इन्द्रियाणाम् उपशमः दमः शमः दमः इति शब्दद्वयं वयं सम्यक् जानीमः। शमः इत्युक्ते किम् अन्तःकरणस्य नियमनं दमः इत्युक्ते इन्द्रियाणां बाह्येन्द्रियाणां निग्रहः। बाह्येन्द्रियाणां निग्रहः कथं भवति? मनसा एव भवति। यद्यपि बाह्येन्द्रियाणि सर्वत्र इदं प्राप्तव्यम् इति गन्तुम् इच्छन्ति तथापि मनः वदति एय్ एवं मा गच्छ तत्र त्वं लगुडताडनं प्राप्नोषि इति लगुडताडनम् इत्युक्ते बीटिङ्ग् प्राप्नोषि इति तत्र मनः बोधयति। परन्तु तत्र मनसि कामनाः भवन्ति एव। मनसः अपि नियमनं कथं भवति? मनसः नियमनं शास्त्र अध्ययनेन एव भवति। वेदान्तशास्त्रस्य अध्ययनेन भवति। एपिक्स् अर्थात् इतिहासानाम् अध्ययनेन पुराणानाम् अपेक्षया इतिहासानाम् अध्ययनेन पुराणेषु अपि तत्र तत्र बहुत्र वर्तते अस्माकं नियन्त्रणम् अधिकृत्य। परन्तु इतिहासम् अस्माकं रामायणं वर्तते महाभारतं वर्तते। तत्र द्वयोः अपि तत्र बहुषु प्रदेशेषु बहुषु स्थलेषु वयं पश्यामः इन्द्रियाणां निग्रहविषये शम दम इत्यादि गुणानां विषये सर्वत्र वयं पश्यामः। इन्द्रियाणाम् उपशमः इति दमः बाह्येन्द्रियाणाम् उपशमः। यज्ञश्च यज्ञाः बहुविधाः सन्ति। तत्र किं चतुर्थाध्याये वयं दृष्टवन्तः द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परि स्वाध्यायज्ञानयज्ञाश्च यतयो संशितौ व्रताः इति श्लोकः अस्माभिः दृष्टः। अत्र द्रव्ययज्ञाः इत्युक्ते यज्ञानां विषयेन द्रव्यविनिमय एव यज्ञः येषां ते द्रव्ययज्ञाः। तत्र सर्वत्रापि बहुव्रीहि समासाः ते शब्दाः सर्वे अपि बहुव्रीहि समासाः। द्रव्यविनिमयं ये कुर्वन्ति ते द्रव्ययज्ञाः। तपोयज्ञाः तपः ये जनाः कुर्वन्ति ते तपोयज्ञाः। तपः एव यज्ञः येषां ते तपोयज्ञाः। द्रव्यविनिमयः एव यज्ञः येषां ते तपोयज्ञाः किं द्रव्ययज्ञाः। एवमेव योगयज्ञाः इत्युक्ते योगः एव यज्ञः येषां ते योगयज्ञाः इति तत्र दृष्टमासीत् खलु। एवं बहुविधाः यज्ञाः सन्ति। न केवलं तत् अस्माकं पञ्चमहायज्ञाः इत्यपि सन्ति। पञ्चमहायज्ञाः इति आरम्भे एव वयं दृष्टवन्तः। नित्यकर्माणि कानि नित्यकर्माणि इत्यत्र
नित्यकर्मसु किं के के विषयाः सन्ति, सन्ध्यावन्दनादि सन्ति, अग्निहोत्रम् अस्ति। अग्निहोत्रम् अस्मिन् काले न कश्चित् अहं न दृष्टवान् अस्मि। कुत्रचित् जनाः अत्यन्तं विरलाः ग्रामेषु सन्ति एतावत्पर्यन्तं, परन्तु नगरे, अहं हैदराबाद् नगरे न दृष्टवान्। एवं, परन्तु तत्र यज्ञाः इत्युक्ते पञ्चमहायज्ञाः इति सन्ति। देवयज्ञः, भूतयज्ञः, स्वाध्याययज्ञः, अतिथियज्ञः इत्यादीनि सन्ति खलु। सर्वमपि सर्वाणि यज्ञानि तत्र महान् क्लेशः नास्ति। महान् क्लेशः नास्ति, परन्तु सर्वे जनाः कुर्वन्ति वा न वा इत्युक्ते बहवः न कुर्वन्ति। अतिथियज्ञः, कश्चित् यत् अतिथिः आगच्छति तस्य आदरेण सत्कारः करणीयः। एवमेव भूतयज्ञः यत्किञ्चित् वर्तते तत् भूतेभ्यः दातव्यमिति। किं लघु लघु विषयाः एव ते, परन्तु ते अपि यज्ञाः उत्तमानि कार्याणि इति कारणात् यज्ञाः यद्यद् उत्तमं कार्यं भवति, यद्यद् लोकसङ्ग्रहार्थम् उपयुक्तं भवति, तत् सर्वमपि यज्ञः, तत् कर्म यज्ञः इति कथ्यते इति वयं दृष्टवन्तः खलु। चतुर्थाध्याये, तृतीयाध्यायादपेक्षया चतुर्थाध्याये वयम् एवं दृष्टवन्तः। एवं दमश्च यज्ञश्च स्वाध्यायः। स्वाध्यायशब्दस्य अर्थः कः? वेदानाम् अध्ययनम् इति आचार्याः लिखन्ति, शङ्कराचार्याः। वेदानाम् अध्ययनं स्वाध्यायः। स्वशाखायाः अध्यायः इत्यपि। अस्माकं वयम् इदानीं सर्वान् वेदान् न पठामः। स्वस्य शाखां पठतु कृपया महाशय इति वेदं वदति, शास्त्राणि वदन्ति। स्वस्य शाखायाः अध्ययनं तदेव अपेक्षितं, तदेव अलम् इति इदानीं कन्सेशन् दत्तम् अस्मभ्यं, परन्तु वयं तदपि न पठामः। स्वस्य अध्यायः स्वाध्यायः इति केचित् एकः व्याख्याकारः लिखितवान्। स्वामी राम सुखदास इति वर्तते खलु हिंदी भाषायां। गीता प्रेस् पुस्तके ते लिखन्ति, राम सुखदास महाशयाः, राम सुखदास स्वामी स्वामिनः वर्णयन्ति। स्वस्य अध्यायः, स्वस्य इत्युक्ते आत्मनः, स्वस्य अध्यायः इत्युक्ते अध्ययनम्, अध्यायः इत्युक्ते अध्ययनं, स्वस्य अध्ययनम् अर्थात् एक्सामिनेशन् ऑफ सेल्फ इति। स्वस्य अध्यायः अथवा स्वस्य अध्ययनं स्वाध्यायः इति ते लिखन्ति। अस्माकं स्वस्य अध्यायः इत्युक्ते कः अर्थः? अस्माकमेव चित्तवृत्तीनाम्, अस्माकमेव कल्पनानाम्, अस्माकं सङ्कल्पानाम् इति स्वीकरोतु, कल्पना इति न, सङ्कल्पानाम्, अस्माकमेव कामानां सर्वेषामपि परिशीलनं, यद्यद् अधमं भवति तस्य वर्जनम्, एवं स्वाध्यायः इति। एवमेव तपः, तपःशब्दस्य अर्थः अपि अग्रिम अध्याये, सप्तदशाध्याये विस्तरेण श्रीकृष्णः वर्णयति। तत्र 6 श्लोकाः सन्ति। किं तपः, तपः अधिकृत्य 6 श्लोकाः सन्ति। सात्विकः तपः, राजसतपः, तामसतपः इति। अन्यत् त्रिविधं, मानसं वाचिकं कायिकम् इति तत्र 6 विधाः, षड्विध तपः तपांसि, षड्विधानि तपांसि, तत्र तपः तपसि तपांसि खलु, तपांसि तत्र वर्णितानि सन्ति। एवं आर्जवं तपः, आर्जवं तपः इति यद्यपि पुंलिङ्गशब्दवत् दृश्यते, नपुंसकलिङ्गशब्दः तपः इति। आर्जवम् इत्युक्ते ऋजुस्वभावः, आर्जवं ऋजुस्वभावः, ऋजुः इत्युक्ते स्ट्रैट् फार्वर्ड् इति वदामः खलु। तस्यापि वर्णनम् अस्ति अन्यत्र। ऋजुत्वमिति वयं सामान्यतः अपि वयं जानीमः। मनस्येकं, वचस्येकं, कर्मण्येकं महात्मनाम् इति जानीमः खलु। मनसा वाचा कर्मणा इति वदामः, त्रिकरणशुद्धिः इत्यपि वदामः, तदेव आर्जवम् इति। त्रिकरणशुद्धिरेव आर्जवम् इति। मनसि एकं, वचसि एकं, कर्मणि एकं, सर्वत्र एकरूपता वर्तते। सर्वेषु स्थलेषु एकरूपता वर्तते इति आर्जवम् इति। अत्र समयः अपि समाप्तः इति मन्ये। अत्र अद्य अद्य विरमामः। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। अद्य तर्हि विरमामः। हरिः ओम् तत्सत्।